Lasya not there. Okay. कल्याणी श्रूयते वा? श्रूयते महोदय। Did I start the broadcast, Kalyani? Yes sir, you started. Okay. यस्य ज्ञानदया सिन्धो रगाधस्य नघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च अथ धीवर्गः बुद्धिर्मनी एक निमिषम् Kalyani, you recite till Karmin, till Vishayindriyam, till that Indriyam you recite. Afterwards I will teach you. बुद्धिर्मनीषाधिषणा धीः प्रज्ञा शेमुषी मतिः प्रेक्षोपलब्धिश्चित्संवित् प्रतिपज्ञप्ति चेतनाः धीर्धारणावती मेधा संकल्पः कर्म मानसम् अवधानं समाधानं प्रणिधानं तथैव च चित्ताभोगो मनस्कारः चर्चा संख्या विचारणा विमर्शो भावना चैव वासना च निगद्यते अध्याहारस्तर्क ऊहः विचिकित्सा तु संशयः सन्देहद्वापरौ चाथ समौ निर्णयनिश्चयौ मिथ्या दृष्टिर्नास्तिकता व्यापादो द्रोहचिन्तनं समौ सिद्धान्तराद्धान्तौ भ्रान्तिर्मिथ्या मतिर्भ्रमः संविदागुः प्रतिज्ञानं नियमाश्रवसंश्रवाः अङ्गीकाराभ्युपगमप्रतिश्रवसमाधयः मोक्षे धीर्ज्ञानमन्यत्र विज्ञानं शिल्पशास्त्रयोः मुक्तिः वैकल्प्यनिर्वाणश्रेयो मुक्ति कैवल्य मुक्तिः कैवल्यनिर्वाणश्रेयो निःश्रेयसामृतम् मुक्तिः कैवल्यनिर्वाणश्रेयो निःश्रेयसामृतम् मोक्षोपवर्गोऽथा ज्ञानमविद्यानहमत् मोक्षोपवर्गोऽथा ज्ञानम् अविद्याहमतिस्त्रियाम् रूपं शब्दो गन्धरस
गन्धरसस्पर्शाश्च विषया अमी गोचरा इन्द्रियार्थाश्च हृषीकं विषयीन्द्रियम् कर्मेन्द्रियं वाय्वादि मनोनेत्रादिधीन्द्रियम्. From here I have to teach. Okay. Tuvarastu kashayo stri. तुवरस्तु कषायो स्त्री तुवरस्तु कषायो स्त्री Madhuro lavana katuhu. मधुरो लवणः कटुः मधुरो लवणः कटुः Tiktom lascharasaf pumsi. तोम्लश्च रसाः पुंसि तिक्तोम्लश्च रसाः पुंसि Tadvatsu shadamitrishu. तद्वस्तु षडमित्रिषु तद्वत्सु षडमित्रिषु Vimardothe parimalaha. विमर्दोत्थे परिमलः विमर्दोत्थे परिमलः Gandhe janamanohare. गन्धे जनमनोहरे गन्धे जनमनोहरे Amodasoti nirhari. आमोदसोति निर्हारी आमोदसोति निर्हारी वाच्यलिङ्गत्वमागुणात्. वाच्यलिङ्गत्वमागुणात् वाच्यलिङ्गत्वमागुणात् समाकर्षीतु निर्हारी. समाकर्षितु निर्हारी समाकर्षितु निर्हारी सुरभिर्घ्राणतर्पणः. सुरभिर्घ्राणतर्पणः सुरभिर्घ्राणतर्पणः इष्टगन्धः सुगन्धिः स्यात्. इष्टगन्धः सुगन्धिः स्यात् इष्टगन्धः सुगन्धिः स्यात् आमोदी मुखवासनः. आमोदी मुखवासनः आमोदी मुखवासनः पूतिगन्धस्तु दुर्गन्धः. पूतिगन्धस्तु दुर्गन्धः पूतिगन्धस्तु दुर्गन्धः विस्रंस्यात् आमगन्धियत्. विस्रंस्यात् आमगन्धियत् विस्रंस्यात् आमगन्धियत् शुक्लशुभ्रशुचिश्वेत. शुक्लशुभ्रशुचिश्वेत शुक्लशुभ्रशुचिश्वेत विशदश्वेतपाण्डराः. विशदश्वेतपाण्डराः विशदश्वेतपाण्डराः अवदातस्सितो गौरः. अवदात्तस्सितो गौरः अवदात्तस्सितो गौरः वलक्षो धवलोऽर्जुनः. वलक्षो धवलोऽर्जुनः वलक्षो धवलोऽर्जुनः हरिणः पाण्डुरः पाण्डुः. हरिणः पाण्डुरः पाण्डुः हरिणः पाण्डुरः पाण्डुः ईषत्पाण्डुस्तु धूसरः. ईषत् पाण्डुस्तु धूसरः ईषत् पाण्डुस्तु धूसरः कृष्णे नीलासितश्याम. कृष्णे नीलासितश्याम कृष्णे नीलासितश्याम कालश्यामलमेचकाः. कालश्यामलमेचकाः कालश्यामलमेचकाः
पीतो गौरो हरिद्रा क्षम्यतां पीतो गौरो हरिद्राभः गौरो हरिद्राभः पीतो गौरो हरिद्राभः अत्र पलाशो इति अस्ति पालाशो इति केचन पुस्तकेषु केषुचित् पुस्तकेषु अस्ति पालाशो हरितो हरित् पालाशो हरितो हरित् पालाशो हरितो हरित् भवत्याः पुस्तके किम् अस्ति पालाशो वा पलाशो वा पालाशो इति अस्ति पालाशो लोहितो रोहितो रक्तः लोहितो रोहितो रक्तः लोहितो रोहितो रक्तः शोणः कोकनदच्छविः शोणः कोकनदच्छविः शोणः कोकनदच्छविः अव्यक्तरागस्त्वरुणः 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 श्वेतरक्तस्तु पाटलः श्वेतरक्तस्तु पाटलः श्वेतरक्तस्तु पाटलः श्यावः स्यात् कपिशो धूम्र श्यावः स्यात् कपिशो धूम्र श्यावः स्यात् कपिशो धूम्र धूमलौ कृष्णलोहिते धूमलौ कृष्णलोहिते धूमलौ कृष्णलोहिते कडारः कपिलः पिङ्ग कडारः कपिलः पिङ्ग कडारः कपिलः पिङ्ग पिशङ्गौ कद्रुपिङ्गलौ पिशङ्गौ कद्रुपिङ्गलौ पिशङ्गौ कद्रुपिङ्गलौ चित्रं किर्मीरकल्माष चित्रं किर्मीरकल्माष चित्रं किर्मीरकल्माष शबलैताश्च कर्बुरे शबलैताश्च कर्बुरे शबलैताश्च कर्बुरे गुणे शुक्लादयः पुंसि गुणे शुक्लादयः पुंसि गुणे शुक्लादयः पुंसि गुणिलिङ्गास्तु तद्वति गुणिलिङ्गास्तु तद्वति गुणिलिङ्गास्तु तद्वति उत्तमरीत्या उक्तवती कल्याणी भगिनी सम्यक् उक्तवती धन्यवादाः धन्यवादः you can mute yourself. I will not mute you. ओके इदानीं यः कोऽपि वक्तुमिच्छति चेत् कृपया अवश्यं वदन्तु। श्यामला रामचन्द्रन् श्यामला रामचन्द्रन् Yes. Yeah, D Varga. D Varga va? Okay, very good. Can I start? Namaskara. Buddhirmanisha dishana diprakyashe mushimatihi prekshopalabdhischit sambit pratipratyapti chetanaha दीर्धारणावती मेधा संकल्प कर्म मानसम स्क्रीन अवधानम समाधानम प्रणिधानम तथैव च चित्ता भोगो मनस्कार चर्चा संख्या विचारणा विमर्शो भावना चैव वासना च निगद्यते अध्याहारस्तर्क ऊहो विचिकित्सा तु संशयः संदेहद्वापरौ चात समौ निर्णय निश्चया मिथ्या दृष्टिर्नातिक
नास्तिकता व्यापादो द्रोहचिन्तनं समौ सिद्धान्तरादान्तौ भ्रान्तिर्मिथ्या. Sir, the screen is going up, the first one, समौ सिद्धान्त. समौ सिद्धान्तरादान्तौ भ्रान्तिर्मिथ्यामतिर्भ्रमः संविदागु प्रतिज्ञानं नियमाश्रवसंश्रवाः अङ्गीकाराप्युपगम प्रतिश्रवसमादयः मोक्षेदि ज्ञानमन्यत्र विज्ञानं शास्त्रयोः मुक्ति कैवल्य निर्वाण श्रेयो निःश्रेयसामृतं मोक्षोपवर्गोताज्ञानम् अविद्याहं मतिश्रियां रूपं शब्दो गन्धरस स्पर्शाश्च विषया अमी गोचरा इन्द्रियार्थाश्च ऋषिकं विषयीन्द्रियं कर्मेन्द्रियं तु पाय्वादि मनोनेत्रादिधीन्द्रियं तुवरस्तु कषायो स्त्री. अद्यैव पाठितं. धन्यवादः. रामकृष्णन् श्रीनिवासन्. राम श्रूयते महोदय? श्रूयते. इंद्र. ओके. स्वर्गवर्गाल इंद्र ओके. इंद्रो मरुत्वान् मघवः विडौजापाकशासनकां वृद्धस्रवा सुनासीरः पुरुहूरः पुरन्दरहां जिष्णुलेर्कर्षभक्षक्रः सदमन्युर्दिवस्पतिः सूत्रावागोत्रभित् वज्री वासवो वृत्रः वृषा वासोष्वधि सुरभतिर् सतीपतिः जम्बभेदी हरिहय स्वारं मुचिसूदनः संक्रन्दनो दुष्यपनस् पुराशान्मेघवाहनः आखण्डल सहस्राक्ष प्रवक्षा तस्य तु प्रिया पुलोमजा सतीन्द्राणि नगरी तमरावती हय उच्चैस्रभासूदो माततिर्नन्दनं स्यात् प्रासादौ वैजयन्तो जयन्त पाकशासनिः ऐरावतो ब्रह्मादंग ऐरावणा ब्रह्मवल्लभाः आदिनी वज्रमस्त्री स्यात् विदुरं पविः शतकोटिस्वरू शम्भो दम्बोली रशनिर्द्वयोः शतकोटिस्वरू We are unable to hear your audio, sir. Internet problem is there, sir. Okay. Next class you can sell. You can remember this Vyomayanam. Next class you can. From there you can tell next class. धन्यवाद सर. वेणु कुसुरी. हरि ओम महोदय. स्वर्गवर्ग विष्णु. ओके. स्टार्ट सर. नारायण विष्णु वैकुंठो विष्टरश्रवाः दामोदरो हृषिकेश केशवो माधव स्वभूः दैत्यारी पुंडरीकाक्षो गोविंद गरुडध्वजः पीतांबरो अच्युत शारंगी विश्वक्सेनो जनार्दन
उपेन्द्र इन्द्रावरज चक्रपाणिश्चतुर्भुजः पद्मनाभो मदिरिपुर वासुदेवोऽस्त्रिविक्रमः देवकी नंदन शौरी श्रीपति पुरुषोत्तमः वनमाली बलिध्वंसी कंसाराचित रथोक्षजः विश्वंभर कैटभजित विधुप श्रीवत्सलांचनः पुराण पुरुषो यज्ञ पुरुषो नरकांतकः जलशायी विश्वरूपो मुकुंदो मर्दनः वासुदेवोऽस्य जनक स एवानक दुन्दुभिः बलप्रद प्रलब्धो बलदेवोच्युताग्रजः रेवती रमणो रामः कामपालो हलायुधः नीलांबरो रौहिणेय सालंको मुसलीहलि संकर्षण क्षीरपाणि कालिंदी भेदनो बलः मदनो मन्मदो मारः प्रद्युम्नो मीनकेतनः कंदर्पो दर्पको नंग काम पंचशरस्मरः शंभरारी मनसिज कुसुमेषु अनन्यजः पुष्पधन्वा रतिपतिर्मकरध्वज आत्मभूः अरविन्दम् अशोकं च चूतं च नवमल्लिका नीलोत्पलं च पंचैते पंचबाणस्य सायिका उन्मादस्तापनश्च शोषणस्तम्भनस्तदा सम्मोहनश्च कामस्य पंचबाणा प्रकीर्तिताः ब्रह्मसूरि विश्वकेतुः स्याद् निरुद्ध उषापतिः लक्ष्मी पद्मालया पद्मकमला श्रीहरिप्रिया इंदिरा लोकमाता माक्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागर कन्यका. धन्यवाद सर. From here you can Rao Mahodaya, US. Rao, US. नमस्करोमि. स्वर्गवर्गः प्रथमतः स्वरव्ययं स्वर्गनाक त्रिशालया श्रीदेव महानुभाव. Okay. स्वरव्ययं स्वर्गनाक त्रिशालया. Little bit of audio. सुरलोको जोद्वे स्त्रियां क्लीबे त्रिविष्टपम् अमरा निज्जरा देवा त्रिदशा विबुधाः सुराः सुपर्वाणः सुमनस तिथिवेशा दिवौकसः आदितेया दिविशतो लेका अतिथिनन्दनाः आदिच्चारभो स्वप्ना अमर्चा अमृतान्दसः बर्हिमुखः कृतभुजो गीर्वाणदानवारयः वृन्दारका दैवतानि पुंसिवा देवतास्त्रियाम् आदित्यभिस्तवश्व सुशिषा भास्वरानिलाः महाराजकसाध्याश्च रुद्राश्च गणदेवताः विद्याधरो अप्सरो यक्ष रक्षो गन्धर्वकिन्नराः पिशाचो कुह्यकसिद्धो भूतोमी देवयोनयः असुरा दैत्येय तनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुताः पूर्वदेवासुरद्विषः सर्वज्ञः सुगतो बुद्धो धर्मराजस्तदागतः समन्त्रभद्रो भगवान् मारजिल्लोकजिज्जिनः षड्विज्ञो दशबलो अद्वैवादी विनायकः मुनीन्द्रः श्रीगणशास्ता मुनिस्याख्यमुनिस्तुयः सचाक्षसिंह सर्वार्धसिद्ध सौद्धोदनिश्च सः गौतमश्चार्कबन्धुश्च माया देवी सुतश्च सः ब्रह्मात्मभूसुरज्येष्ठः परमेष्टि पितामहः हिरण्यगर्भो लोकेश स्वयंभूश्चतुराननः दाताक्षयो निर्दिहिणो विरिञ्चि कमलासनः षष्ठा प्रजापतिर्वेदा विधाता विश्वसृड्विधिः विष्णुर्नारायण कृष्णो वैकुंठो विष्णुरस्रवाः दामोदरो हृषीकेशः केशवो माधवस्वभुः दैत्यार्हि पुंडरीकाक्षो गोविंदो गरुडध्वजः पीताम्बरोच्युतस्यान्मे विश्वक्सेनो जनार्दनः उपेन्द्रो इन्द्रावर्ज चक्रपाणि चतुर्भुजः पद्मनाभो मधुरिपुः वासुदेवस्त्रिविक्रमः देवकी नंदन शौरी श्रीपति पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरथोक्षजः विश्वंभर कैटभजित् विधु श्रीवत्सलांचनः वासुदेवोऽस्य जनक स एवानकदुन्दुभिः बलभद्र प्रलम्बग्नो बालदेवोच्युताग्रजः रेवती रमणो राम कामपालो हलायुधः नीलांबरो रहुणीय सालांको मसलीहली संकर्षण क्षीरपाणिः
कालिंदी भेदनो बलः मदनो मन्मदो मारः रज्यं नो मित्येतनः. धन्यवाद सर. From here we have to stop. One second. So we will do some meanings. We have some time. Questions I will take tomorrow. We will close for today. We are in D Varga. So Buddhir, Manish, Buddhi, etc. All those things are defined. Now we are, I think we finished Moksha and Apavarga. Now we are in Rupam, Shabdo, Gandha, Rasaha, Sparshascha, Vishaya, Ami, Gochara, Indriyarthascha, Rishikam, Vishayindriyam. These things we have to. These 3 lines we will understand today. Rupam, Shabdo, Gandha, Rasaha, Sparshascha, Vishaya, Ami. So they are called as Tanmatras. So there are 5 these are we have to understand these 3 lines. We have to understand in an integrated way. First is there is something called Karmendriya. There is something called Jnanendriya. There are 5 Karmendriyas. The Karmendriyas are by which we do actions. Vak, Pani, Pada, Guhya, Guda. Okay. These are called as Karmendriya. Jnanendriya are the Netra, Shrotra, Nasika, Jihva, Tvak, and Manas. You add Manas to it. So these are 5 Karmendriyas plus 6 Jnanendriyas, 11 Indriyas. And what this is telling is Rupam, Shabdo, Gandha, Rasa, Sparshascha, Vishaya, Ami. There are some Vishayas. Vishaya, what are these Vishayas? These Vishayas are Rupa. Rupa is generally the form. Shabda is the sound. Gandha is the smell. Sparsha is the touch. Rasa, Sparsha, sorry. Rasa is the taste. Sparsha is the touch. These 5 things are called as Vishayaha. Now, through the Jnanendriyas, like through the Netra, which is one of the Jnanendriyas, you will get to know the Rupa. Through the Shrotra, which is one of the Shrotra means ear, you will get to know the Shabda. Through the Nasika, which is the are you able to hear me? Kalyani? Yes, sir. Through the Nasika, you will be able to feel the smell. Through the Jihva, you will be able to feel the Rasa or the taste. Through the Tvak means the skin, you will be able to feel the touch. So these are Jnanendriyas. So through the Jnanendriyas, what he is telling is, you can get to know the Vishayas. The Vishayas are Rupa Ras, Shabda, Rupa Gandha Rasa Sparsha, Rupa Shabdo Gandha Rasa Sparsha. These are the order. This is the order. Rupa Shabda Gandha Rasa Sparsha. So what Amarasima is telling? Ami Vishaya, Rupam, Shabdaha, Gandhaha, Rasaha, Sparshaha, Ami Vishayaha. These are called as Gocharaha. Their synonym for these Vishayas are now Vishaya Gocharaha. They can be called as Gocharaha or Indriyarthaha. They can be called as Gocharaha or Indriyarthaha. The Indriya itself is called by 3 names.
Rishikam, Vishayindriyam. Rishika is one name. That is why Hrishikesha. Vishnu, Mahavishnu is called as Hrishikesha because he is the Lord of Indriyas. Rishika, Vishayi, Vishayin Shabda, Nakaranta Vishayin Shabda. Indriya, Indriya is also Akaranta Napumsakalinga. Indriyam Shabda. Rishika, Rishikam, Rishike, Rishikani is also Napumsakalinga Shabda. So 3 Napumsakalinga Shabdas for the Indriyas. Next, Karmendriyam to Paivadi. Paivadi, Payu is the Gudasthana, the Mooladhara Chakra Gudasthana. So Karmendriyam to Paivadi, Manonetradi Dindriyam. So he has not defined the Karmendriyas. He is telling Karmendriyam to Paivadi. So I am defining from the Vyakhyana, or we know, all of us know which are the Karmendriyas. So if you, Payu is actually Guda. Then you have Vak, Pani, Pada, Guhya, Guda. So these are the 5 Karmendriyas. Manonetradi Dindriyam. Dindriyam is nothing but Buddhir, Manisha, Dishana, Di Indriyam. So Jnanendriyam. Jnanendriyas are the Netra, Shrotra, Nasika, Jihva, Tvak. These are the Jnanendriyas. So this is the classification of the Indriyas. Man taken into the Manonetradi. That is why he is clarifying by telling us to include Manas. Sometimes Manas is taken outside and told 5 plus 5 plus 1. But now he is telling Manonetradi Dindriyam. Our friend is directly telling you please include Manas and in the Dindriyam, which is the Jnanendriyas. So there are 5 Karmendriyas, 5 Jnanendriyas plus Manas. So 11 Indriyas, which help us do our actions and also to feel the Vishayas. The 5 Vishayas which we feel through the Jnanendriyas are the Rupa, Shabda, Gandha, Rasa, Sparsha. That is what he is defining. I'll just see what else is told. So in the Kshiraswami Vyakhyana, what is given is Payupastham Panipadam Vakchaivendriya Sangraha Utsarganandanatyaga Utsarga Utsarganandanatyaga Gatya Lapascha Tatkriyaha. So there are some kriyas for these Karmendriyas. Next, Dindriyas, Manonetradini Dindriyas, Manakarno Tatha Netre Rasanacha Tvacha Saha Nasika Cheti Shattani Dindriyani Prachakshate. These are the standard Vyakhyana shlokas which you can see in the Vyakhyana Granthas, Kshiraswami and others. So today I have some other class and other things at 6:30. So we will stop here. I will take the questions etc. tomorrow. So we'll continue the class tomorrow. Okay. Swasti prajabhyah paripalayantam nyayena margena mahimahishah go brahmanebhyah shubhamastu nityam loka samasta sukhino bhavantu loka samasta sukhino bhavantu. Dhanyawadaha.